उच्चारित पूर्वग्रहगुणविशेषेण विशिष्टायां शुभपुण्यतिथौ यजमान्नामोच्चार्यः गोत्रोच्चार्यः आलिमानगोत्रोत्पन्नोऽहं श्रीमती वीणा साहा पतिस्वर्गीय नन्दगोपाल साहा पुत्र अर्णव साहा यजमानस्य नाम्नि अग्रे कर्मणि महाकालेश्वर मृत्युञ्जयलिङ्गोपरि पयादिपञ्चामृतपूजनकर्म करिष्ये। वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरां वन्दे पशूनां पतिं वन्दे सूर्यजसाङ्गवाहिनिनयनां वन्दे मुकुन्दप्रियां वन्दे भक्तजनां श्रियं च वरदां वन्दे शिवां शङ्करां नमः। शम्भवाय च मयो भवाय च नमः। शङ्कराय च मयस्कराय च नमः। ये च शिवतराय च। ॐ एतावानि च महिमातो जायांश पूरुगः पादोष विश्वाभूतानि त्रिपादशामृतं दिवे त्रिपादोर्बहुदत्पुरुगः पादोषेह पुनः ततो विघन् वक्रामक्षासनानसने अभि पाद्योः पाद्यं समर्पयामि, हस्तयोः अर्घ्यं समर्पयामि, मुखे आत्मनीयं समर्पयामि, सर्वाङ्गस्नानं जलं समर्पयामि, सर्वाङ्गस्नानान्तेन मा ॐ पञ्चनद्याः सरस्वतीमपि अञ्चितः सरस्वती तु पञ्चधासो देशे भवशरिता। ॐ शुद्धोदकस्नानं मा निकामे निकामेनः पर्जन्यो वरेखतु फलवत्यो नो खदयः प्रत्यन्ताञ्जो गक्षेमो नः कल्पताम्। ॐ दधिक्रावणो अकारिखं जिष्णुरसवश्यवाजिनः शूरभिनो मुखात्करप्रण आयो गुखितारिखता पयसस्तु समुद्भूतं मधुराम्लं शशिप्रभां दध्यानितं मया देव स्नानार्थं प्रतिगृह्यतां। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्तेन ॐ घृतं घृतपावानः पिबतं वशं वशापावानः पिबतान्तरिक्षविरस्वाहा दिशाः प्रदिश उद्दिशो दिभ्यः स्वाहा। समुदपन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदर्शयामि स्नानार्थं प्रतिगृह्यताम्। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्तेन ॐ मधुपातारितायते मधुचरन्ति सिन्धवः मार्ध्वीनः शन्तोखदेहे मधुनग्धमुदोखसो मधुमत्पार्थिवगोरजः मधुद्यौरतुनः पिता मधुमान्नो वनस्पतेर्मधुमावतसोर्जः माध्वीर्गावो नाः पुष्परेणु समुद्भूतं सुस्वादुं मधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यतां। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्तेन स्नानं मा ॐ अपागुरसमुद्वयस गोसूर्ये सन्तगो समाहितं मा अपागुरसस्य जोरस्तम्भो गृह्णामुतमवयमग्रहीतोषेन्द्राय त्वा जुटं गृह्णामि तेजो निरिन्द्राय त्वा तमं मा इक्षुरसमुद्भूतं शर्करां पुष्टिदां शुभां मलापहारिका दिव्यं स्नानार्थं प्रतिगृह्यतां। शुद्धोदकस्नानान्तेन पञ्चामृतस्नानं मा ॐ ऊक्ष मे शोणिता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धि च मे सपीति च मे कीर्ति च मे वृष्टि च मे जैत्रं च मे औद्यं च मे तेन कल्पन्तां। ॐ निकामे निकामेनः पर्जन्यो वरेखतु फलवत्यो नो खदयः प्रत्यन्ताञ्जो गक्षेमो नः तां मा शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्तेन गन्धोदकं मा ॐ गन्धर्वत्वा विश्वावसोः परिदधातु विश्वस्यारिष्टै यजमानस्य परिधिरसग्निरीडयेडिताः मलयाचलशम्भूतं चन्दनागरुशम्भवं चन्दनं देवदेवेशा स्नानार्थं प्रतिगृह्यतां। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्तेन असभस्मोदकं मा ॐ त्रायुखं जमदग्नेः कश्यपशत्रायुखं मा जदेवे क्षुत्रायुखं तन्नो असु त्रायुखं मा नमः। शम्भवाय च मयो भवाय च नमः। शङ्कराय च मयस्कराय च नमः च सेवतराय च। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्तेन कैः पर्येति बाहुञ्जाया हेतिं परिबाधमानः तग्नो विश्वावयनानि विद्वान् पुमान् पुमाग्युषं परिपातु विश्वाताः। नमस्करोमि। प्रियन्तान्नमम त्र्यम्बकं यजामहे सुगन्धिं पुटिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ नमस्ते रुद्रमन्यभवतोतैघवे नमः बाहुभ्यामुदिते नमः जातिर्शिवातनूरघोरा पापकाशिनी दयान तन्वासन्तमया गिरिसन्ताभिजागतेः जामिकों गिरिसन्तास्ते विवर्गत्वे शिवाङ्गां कुर्माहि गोसेः पुरुषां जगदा शिवेन वशदा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदन्विकोशमना सदा द्यवोचादधिव्यक्तः प्रथमो देव्यो विकान् सर्वान् जामं सर्वाजानोधराचिः पराशुवासुताम्रोमङ्गलः जे चैन गुरुद्राभितो दिगिसहस्रो वैखा गुहेडयी महेशो जो वत्पत्नीलग्रीवो विलोहितः मृयादिनः नमोऽस्तु नीलग्रीवाय सहस्राख्याय मीरुके यतो जिह्वानुहन्तेभ्यो करन्मः प्रमुञ्च धन्वनपूर्वाग्नुर्जामा भगवो पाभिजन्धनोः कपर्दिनो शल्यो बाणबाहुताने सन्निसजैखापनिगङ्गदेः जातेः ते निष्टमहते बहुवते धनुः तयास्मान् विश्वदत्तमयस्मया परिभुजा परिते धन्वनोः हेतिरस्मान् बेणक् विश्वतः दोषद्वारेऽस्मान् निधैतं आवाचमुखाशिवो नः सुमनः नमस्तायुधायाना तदाग्नेवाभ्यामुते नमो बाहुयन्तवधन्वने मानो महन्तमतमानो हृगं मानो क्षन्तमतानुकितं मा मानो वदेः पितरं मोदमातरं मानः प्रियतन्वो रुद्रारेरिगः मानसोगे धने मानायुमानो गोघुमानो स्वे कुरेरिगः मानो वीरानुतभामिनो पतिरेह विघ्मन्ताः सदा त्वाह वामयद्यौः शान्तिरान्तरिकुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदेः शान्तिः वनस्पतयः शान्तिर्स्वे देवाः सर्वं शान्ते शान्तिरेव शान्ते श्यामा शान्तिरेधि। ओं सर्वेषां वायवेगनाङ्कुशेना विकिञ्चति देम्बुटिवर्धनं मार्वारुकमिव बन्धनान् त्योर्मुखीयमामृतात्। Vishwanath.